वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्त्यसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। ఓం నమో భగవత్యై పద్మకాసారమధ్యగతాయై నమో నమః. శుభోదయం. సుఖాన్ని అందించేటువంటి చక్కని శ్రీ క్రోధినామ సంవత్సరం ఉత్తరాయణం, గ్రీష్మ ఋతువు, ఆషాఢమాసం, కృష్ణపక్షంలో కూడినటువంటి చతుర్దశి తిథిపూర్వకంగా సాగుతూ ఉన్నటువంటి చక్కని శుక్రవారం నాడు అదిగో మాతృమూర్తి మాంగళ్య దేవత పద్మసుందరి అయినటువంటి అమ్మ మంత్రమూర్తి పద్మావతీదేవి తమ యొక్క నిత్య తీరు కళ్యాణోత్సవ విశేషాన్ని నిర్వహించుకుంటూ భక్తులను అనుగ్రహిస్తున్నటువంటి శుభంకరమైనటువంటి క్షణాలు. సురక్త పద్మపత్రాభకర పాదతలే శుభే, సురక్త పద్మపత్రాభకర పాదతలే శుభే, సురత్నాంగదకేయూర కాంచీనూపురశోభితే, యక్షకర్దమ సంలిప్త సర్వాంగే కటకోజ్వలే. అదిగో చక్కగా అమ్మవారు అందమైనటువంటి వధువుగా రాకుమారిగా ఎర్రని వర్ణంతో కూడినటువంటి చక్కని తామర రేకుల వంటి అరకాళ్ళ కాంతితో, అరికాళ్ళ కాంతితో ప్రకాశవంతమైనటువంటి పాదపద్మ ద్వంద్వం కలిగినటువంటిది, రత్నాలు పొదిగినటువంటి అందమైనటువంటి భుజకీర్తులు, కాంచీ నూపురాలు శబ్దం చేస్తున్నటువంటి ఆభరణాలు పునంతు విశ్వ ఆయవః జాతవేదః పవిత్రవత్ పవిత్రేణ పునాహిమా శుక్రేణ దేవదీద్యత్ అగ్నే క్రత్వా క్రతో గుమ్రనో యత్తే పవిత్రమర్చిషి అగ్నే వితతమంతరా బ్రహ్మతేన పుణీమహే ఉభాభ్యాం దేవ సవితః పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పుణీమహే వైశ్వదేవీ పునతి దేవ్యాగాత్ యస్యై బహ్వేస్తనవో వీతపృష్ఠాః తయా మదంతః స్వధమాద్యేషు వయజ్ఞస్యామపతయోరయేణాం వైశ్వానరో రశ్మిభిర్మా పునాతో వాతః ప్రాణేన శిరోమయో భూః ద్యావా పృథివీ పయసా పయోభిః ఋతావరే యజ్ఞయేమా పునేతాం బృహద్భిః సవితస్త్రిభిః పరిశిష్టైర్దేవమన్మభిః అగ్నే దక్షైః పునాహిమా येन देवा अपुनता येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुणीमहे यः पावमानेरध्येति ऋषिभिः संभृतगं रसम् सर्वगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानेर्यो अध्येति ऋषिभिः संभृतगं रसम् तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधोदकं पावमाने स्वस्तयनेः सुदुःहि पयस्वतेः ऋषिभिः संभृतो रसः
ब्राह्मणेष्वमृतकं हितं पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्त्ययनेः सुदुःखिघृतश्रुतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु माः प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयम् तेन ब्रह्मविदो वयं भूतं ब्रह्म पुणेमहे इन्द्रसुनीते सह वा पुनातो सोमस्वस्त्या वरुणः समेच्य यमो राजा प्रवृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्त्वद्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। वनस्पतिभ्यो अभिसम्भृतं पयाः तान्नैषमोऽर्जं दत्तमरुतस्सज्ञारभाना अश्मज्ञस्ते त्वन्मयेतवोऽर्जं विष्मस्तं ते सुगृच्छतो इमामे अग्न इष्टगाधेन वस्वन्ते काच दश च दश च शतं च शतं च सहस्रं च सहस्रं चायुतं चायुतं जनयुतं जनयुतं च अर्बोधं च न्याक्बोधं च समुद्रश्च मध्यं चान्तश्च परार्धश्च एतामे अग्न इष्टगाधेन वस्वं समुद्रामुष्म्य लोके ऋतवस्थारता वृथा ऋतुष्ठास्थारता वृधाः घृतश्च्युतो मधुश्च्युतो विराजो नाम कामदुघा अक्षेयमाणाः समुद्रस्य त्वावकयाज्ञापरययामसे पावको अस्मभ्यज्ञ शिवो भवान् हिमस्य त्वा जरायुणाज्ञापरययामसे पावको अस्मभ्यज्ञ शिवो भवान् अपज्मन्नुपवेतसेवातरणदेष्ट्वा अग्नेः पित्तमपामसि मण्डो गिताभिरागहि सेमन्नो यज्ञं वा भगवार्नग् शिवं क्रुध्ये अपामिदन्ययनग् समुद्रस्य निवेशनम् अन्याग्स्ते अस्मत्तापं दहेतयः पावको अस्मभ्यग् शिवो भवा अग्नेः पावकरोचिषा मन्द्रया देवजिह्वया आदेवान् वक्षयक्षे च स नः पावकदे देवाग्ने देवां इह वः उपायज्ञ हविश्च नः पावकयायश्चितयन्त्या कृपाक्षामण्डरुचौषसो न भानुना पूर्वन्नयामन्नेतशस्य नोरणाय
घृणेन तादृशानो अजराः नमस्ते हरसे शोचिषे नमस्ते अस्त्वर्चिषे अन्याग्नस्ते अस्मत्तापन्दहेतयः पावको अस्मभ्यग्ने शिवो भवान् निषदेवेळप्सुषदेवेड्बारिषदेवेड्बानसदेवेड् स्वर्विदेवेड् ते देवा देवानां यज्ञयानाग् संवत्सरे नमुपभागमासते आहुतादो हविषो यज्ञ अस्मिन् स्वयं पिबन्तु मधुनो घृतस्य ते देवा देवेष्वधे देवत्वमायिन्य ब्रह्मणः पुर एतारो अस्य तेभ्यो नरते पवते धाम किञ्चन नते दिवो न पृथिव्या अधिस्नुषो प्राणदा अपानदा व्यानदा वर्चोदा परिभूताः अन्याग्नस्ते अस्मत्तापन्दहेतयः पावको अस्मभ्यग्ने शिवो भवा अग्नस्तिग्मेण शोचिषाया सद्विश्वन्यत्रिणम् अग्निर्नो वनुते रयं य इमा विश्वा भुवनानि जुह्वदिशिर्होतान्यसेदत् पितानाः स आशिषा द्रवेणमिच्छमानः प्रथमच्छदवारां आविवेश यज्ञस्वेदासेदधिष्ठानमारम्भानं गतमस्वित्कथासेद यतो भूमिं जनयन् विश्वकर्मा विद्यामौर्णान्महिना विश्वचक्षाः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्मात् संबाहुभ्यां धमादिसम्पतत्रैर्द्या वा भूमे जनयन् देवयकाः यज्ञस्वद्वनाङ्गौषवृक्षाशयतो या वा पृथिवे निष्ठतक्षोः मनीषिणो मनसा पृच्छते दुदद्यदध्यतिष्ठत् भुवनानि धारयन् ताते धामानि परमानि यावमाया मध्यमा विश्वकर्मन्नुते माम् शिक्षा सखेभ्यो हविषस्वधाव स्वयं यजस्वदन्वं प्रधानः वाचस्पतिं विश्वकर्माणमूतय मनोजुवम्बाज अध्याहो वेमा स न विश्वानि हवानानि जोषद्विश्वशम्भो तवसे साधुकर्मा विश्वकर्मन् हविषा वावृधान स्वयं यजस्व पृथिवी मुदद्यां मुह्यं वन्ये अभितः सपत्ना इहास्माकं मघवासुरिरस्तो विश्वकर्मन् हविषा वर्धनेन त्राता रवीन्द्रमकृणोरयुध्यं तस्मै विषसमानमन्तभूविनयमुग्रो विहव्यो यथा सत् चक्षुषः पिता मनसा हि धीरो घृतमेन अजनन्नं नामाने यदेदन्ता अददृशन्त पूर्व आदित्या वा पृथिवे अप्रथिताम् विश्वकर्मा विमानाद्विहाय दाता वेदाता परमोदसन्द्रक् तेषाः मिष्टानि समिषामादन्ते यत्र सप्तऋषेन् पर एकमाहो नः पिता जनिता यो वेदाता धामः निवेदभुवनानि विश्वा यो देवानां नामधा एक एव तज्ञासं
प्रश्नं भुवनायन्त्यन्या त आयजन्तद्रवेण समस्मार्षयः पूर्वे जरितारो न भूनाम् असोर्ते सोर्ते रजसि निषत्य भूतानि समगृह्मन्यमाने परो दिवा परयेण पृथिव्या परो देवेभिरसोरैर्यदस्ते कज्ञस्वद्गर्भं प्रथमं दध्र आपो यत्र देवाः समपश्यन्त पूर्वे तमिद्गर्भं प्रथमं दध्र आपो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभा अध्यकमर्पेत यस्मिन् विश्वानि भुवनानि तस्थः न तं वेदाथय इमा जजानान्यद्विष्मागमन्तारं बभूव निहारेण प्रावृता जल्प्या च सुतृप उग्धशासश्चरन्ते विश्वकर्माह्यजनिष्ठदेव आदित्यं धर्वो अभवद्वितीयः तृतीयः पिता जनितौषधीनामपाङ्गर्भं व्यदधात् पुरुत्रा आशुशिषाः नो वृषभो न भीमो घनक्षोभनश्चर्षणीनाम् सङ्क्रन्दनो निमिष एकवीरशतज्ञसेना अजयत्साकमिन्द्राः सङ्क्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्साहध्वयुधो नरयिषो हस्तेन कृष्णा स यशो हस्ते स निषङ्गभर्वशे सज्ञ स्रष्टा स युध इन्द्रो गणेन सज्ञसृष्टजत्सोमपाबाहुषद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परेदीयारथेन रक्षोः मित्रा अपबाधमानः प्रभञ्जन् सेना प्रवृणो युधाजयन् अस्माकमेध्यवितारथानाम् बलवेज्ञायस्थवेरः प्रवेरः सहस्वान् वाजे सहमान उग्रः अभिवेर अभिसत्त्वा सहोजा येत्रमिन्द्ररथमातिष्ठ गोविद गोत्रभेदं गोविदं वज्रबाकुञ्जयन्त मज्मप्रमृणन्त मोजसा किमज्ञ स जात अनो वीरयध्वमिन्द्रज्ञ सखायो अनो सज्ञरभध्वम् अभिगोत्राणि सहसा गाहमानो दयो वीरशतमन्योरिन्द्राः दुश्चवनः प्रतनाशाळ ध्योस्माकज्ञ सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमाः देवसेनानामभिभञ्जतेनाञ्जयन्तेनां मरुतो यन्त्वग्रम् इन्द्रस्य वृष्णोवरुणस्य राज्ञा आदित्यानां मरुताग्निशब्द उग्रम् महामानसां भवनच्यवानां घोषो देवानां जयतामुदस्थात् उद्धर्षयमघवन्नायुधान्युत्सत्त्वानां मामकानां मनाग्नसे उद्भ्रत्राहन् वाजिनान्यद्रथानां जय जयदायन्तु घोषाः अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या विषावस्ता जायन्तो अस्माकं वीरा उत्तरे भवन्त्वस्माओ ओ देवा अवताहवेषु
अमेषाञ्चित्तं प्रातिलोभयन्ते गृहाणाङ्गान्यप्ये परेः अभिप्रेहि निर्दाह हृत्वशोके रन्देन मित्रास्तमसा सचन्ताम् अवसृष्टा परापदशरव्ये ब्रह्म सज्ञषिते गच्छामित्रान् प्रपद्यस्व मामेषां कञ्चनोच्छेषा प्रेताजयदा नर इन्द्रो वशर्मा यच्छतो उग्रावस्सन्तो बाहवो नाधृष्या यथा सथा असव्यासेनामरुतः परेषामभ्ययितेन ओजसा स्पर्धमानाम् ताङ्गोहत तमसा पौव्रतेन ताङ्गोहत तमसा पवृते यथा अन्यो अन्यन्न जानन् यत्र बाणाः सम्पदन्ति कुमारविशिखा एव तन्न इन्द्रो बृहस्पतिरदेते शर्मा यच्छतु विश्वाः शर्मा यच्छतु वर्माणि ते वर्माणाच्छादयामि सोमस्त्वा राजा मृतेनानो वस्ताम् पुरोर्वरेयो वरुणस्ते कृणोतु जयन्तन्त्वानो देवामादन्तु उदेहनमुत्तरान्नयाग्नेघृतेनाहुता रायस्पोषेण सज्ञसृज प्रजया अजबहुं क्रुद्धि इन्द्रेमं प्रातरान्नायस जातानामसद्वशी समेनं वर्चसा सृज देवानां भागदा असत् यस्य कुर्मो गृहे हविस्तमग्नेवर्धयात्वं तस्मै देवा अधिब्रवन्नयञ्च ब्रह्मणस्पतेः उदत्वा विश्वे देवा अग्ने भरन्तु चित्तेभिः स नो भव शिवस्त्वग्ने सुप्रदेको विभावसः पञ्चदिशो देवेर्यज्ञमवन्तु देवी कपामदन्द्वर्मतिं बाधमानाः रायस्पोषे यज्ञपतिमा भजन्ते रायस्पोषे अधि यज्ञा अस्तात् समेध्ये अग्ना अधि मामहन उग्धपत्रयेभ्यो गृभीतः तप्तं घर्मं परिगृह्यायजन्तोर्जायद्यज्ञमयजन्त देवाः देव्याय धर्त्रे जोत्रे देवश्रे श्रीमाना शतपयाः परिगृह्य देवा यज्ञमायन् देवा देवेभ्यो अध्वर्यन्तो अस्थः वेदज्ञ हविष्यमितज्ञ शमिता यजध्ये तुरेयो यज्ञो यत्र हव्यमेते ततो वाका आशिषो न जुषन्ताम् सूर्यरश्मिर्हरे केशः पुरस्तात् सविता ज्योतिरुदयाम् अजस्रम् तस्य पूषा प्रसवे याति विद्वान् सम्पश्यन् विश्वा भुवनानि गोपाः इमान एष दिवो मध्य आस्तापप्रिवान् रोदसे अन्तरिक्षम् स विश्वाचेरभिचक्रे घृताचेरन्तरा पूर्वमपारञ्चकेतुम् उक्षा समुद्रो अरुणस्व पर्णः पूर्वस्य योनिम् पितुराविवेश मध्ये दिवो निहेतः पृश्निरश्मा विचक्रमे रजसस्पात्यन्तौ इन्द्रं विश्वावेवृधन् समुद्रव्याजसङ्गिराः रथेतमग्नरथेनां वाजानाज्ञसत्पातिं पतिं देवहोर्यज्ञः च वक्षत्सुम्नहोर्यज्ञः च वक्षत् यक्षादग्निर्देवो देवा च वक्षत् वाजस्य मा प्रसव उद्ग्राभेणोदग्रभेत्
अधा सपत्नानिन्द्रो मे निग्राभेणाधरां अकः उद्ग्राभं च निग्राभं च ब्रह्मदेवा विवृधन् अधा सपत्नानिन्द्राग्ने मे विशोचेनान्यस्यताम् क्रमध्वमग्निनानाकमुख्यग्हस्तेषु बिभ्रतः दिवस्पृष्टग्स्वर्गत्वा मिश्रा देवेभिराध्वं प्राचीमनप्रदेशं प्रेहे विद्वानग्नेरग्ने पुरो अग्निर्भवेह विश्वा आशादीद्या न विभाष्योर्जन्नो देहे द्विपदे चतुष्पदे पृथिव्या अहमुदन्तरिक्षमारोहमन्तरिक्षाद्दिवमारोहम् दिवो नाकस्य पृष्ठात् स्वर्ज्योतिरगामहम् स्वर्यन्तो नापेक्षन्त आद्याज्ञरोहम् तिरोदसे यज्ञय विश्वतोद्धारज्ञसु विद्वाज्ञसोमिते निरे अग्ने प्रहि प्रथमो देवयताञ्चक्षुर्देवानामुतमर्त्यानाम् यक्षमाणा भृगोभिः सजोषा स्वर्यन्त यजमाना स्वस्ति तत्तोषा सा समानसा विरोपेधापयेते शुशुमेकज्ञसमेचे याभाक्षमा रुक्मा अन्तर्विभाति देवा अग्निं धारयन्द्रविनोदोः अग्ने सहस्राक्षशतमूर्धं छदन्ते प्राणाः सहस्रं यानाः त्वग्ने सहस्रस्य राय ईशिषे तस्मै ते विधेमवाजाय स्वाहा स्वपर्णासि गरुत्मान् पृष्ठे पृथिव्यासेता भासान्तरिक्षमा प्रणज्योतिषा दिवमुत्तभानतेजसा देश उद्रगः आजुह्वानः सुप्रतेकः पुरस्तादग्ने स्वयोनिमासेद साधुया अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवाय च मानश्च सेदतः सावितुर्वरेण्यस्य चित्रामाहं वृणे स्वमतिं विश्वजन्याम् यामस्य कन्वो अदोहत्प्रपीनाग्सहस्रधारां पयसा महेन्द्राम् विधेमते परमे जन्मन्नग्ने विधेमस्तमैरवरे स्वधस्थे यस्मात् योनेरुदारे धाय जेतं व्रत्वे हवेग्नेशे जुहुरे समिद्धे प्रेद्धो अग्ने देदेः पुरो नोजस्रया सोर्म्याय वेष्ठा त्वाग्नेशस्पन्द उपायन्ति वाजाः अग्नेतमद्याश्वन्नस्तोमे क्रतुन्न भद्रग्हृदि स्पृशम् हृद्यामात ओहेः चित्यञ्जुहोमि मनसा घृतेन यथा देवा इहागमन् वेदिहोत्रार्ता वृधाः पद्ये विश्वस्य भूमनो जुहोमे विश्वकर्मणे विश्वाहादाभ्यग्हविः सप्तते अग्ने समेधः सप्त जिह्वा सप्तर्षय सप्तधाम प्रियाणे सप्तहोत्रा सप्तधात्वा यजन्ते सप्तयोनिराप्रणस्व घृतेन स्वाहा शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिष्माग्रश्च शुक्रश्च ऋतपाश्चात्यग्रहाः एद्रञ्चान्याद्रञ्च सद्रञ्च प्रते सद्रञ्च मितश्च सम्मेतश्च सभाराः ऋतजिच्च सत्यजिच्च सेनजिच्च शोषेणश्च अन्ते मित्रश्च दूरे अमित्रश्च गणः
ऋतश्च सत्यश्च ध्रुवश्च धरुणश्च धर्ता च विधारयः ईदृक्षास एतादृक्षास ओषुणः सदृक्षास प्रति सदृक्षास एतना नितासश्च सम्मेतासो नो अद्य सभारसो मरुतो यज्ञ अस्मिन् स्वतः वाग्नश्च प्रघासी च सान्तपनश्च गृहमेधि च त्रीळि च शाके च अज्येषि इन्द्रं देवेर्विशो मरुतो नो वर्त्मानो भवन्यथेन्द्रं देवेर्विशो मरुतो नो वर्त्मानो भवन् एवमिमं यजमानं देवेश्च विशो मानुषेश्चानो वर्त्मानो भूयासुः। ओम द्विष्मः यः च नः द्वेष्टि तं वः जम्भे दधामि आयोः त्वा सदने सादयामि अवतः छायायाम् नमः समुद्राय नमः समुद्रस्य चक्षसे परमेष्ठी त्वा सादयतु दिवः पृष्ठे व्यचस्वतीं प्रथस्वतीं विभूमतीमिति विभूमतीं प्रभूमतीमिति प्रभूमतीं परिभूमतीमिति परिभूमतीं दिवं यच्छा दिवं दृगंहा दिवं मा हिगंसीः विश्वस्मै प्राणायेति प्राणाय अपानायेत्यप अनाय व्यानायेति वि अनाय उदानायेत्युत अनाय प्रतिष्ठाय इति प्रतिष्ठायै चरित्राय सूर्यः त्वा अभीति पातु मह्या स्वस्त्या छर्दिशा शन्तमेनेति शन्तमेनातया देवतया अङ्गिरस्वत् ध्रुवा सीदा प्रोथत् अश्वः नायवसे अविश्यन् यदा महः संवरणादिति संवरणात् व्यस्थादिति वि अस्थात् आत् अस्या वातः अन्विति वाति शोचिः अधा स्म ते व्रजनं कृष्णम् अस्ति अग्निः मूर्धा दिवः ककुत् पतिः पृथिव्याः अयम् अपां प्रेतागुंसि जिन्वति त्वाम् अग्ने पुष्करात् अधीति अथर्वा निरिति अमन्थता मूर्धः विश्वस्य वाघतः अयम् अग्निः सहस्रिणः वाजस्य शतिनः पतिः मूर्धा कविः रयीणाम् भुवः यज्ञस्य रजसः च नेता यत्र नियुद्भिरिति नियुतभिः सजसे शिवाभिः दिवि मूर्धानं दधिषे सुवर्षामिति सुवः सां जिह्वाम् अग्ने चकृषे हव्यवाहमिति हव्यवाहम् अबोधि अग्निः समिधेति सम् इध अजनानाम् प्रतीति धेनुम् इव आयतीमित्या आयतीम् उषासम् यह्वाः इव प्रेति वयाम् उज्जिहाना इत्युत जिहानाः प्रेति भानवः सिस्रते एनाकम् अच्छा अवोचामा कवये मेध्याय वचः वन्दारो वृषभाय वृष्णे गविष्ठिरः नमसा स्तोमम् अग्नौ दिवि इव रुक्मम् अर्व्यञ्चम् उर्व्यञ्चम् अश्रेत जनस्य गोपा इति गोपाः अजनिष्टा जागृभिः अग्निः सुदक्ष इति सुदक्षः सुविताय नव्यसे घृतप्रतीक इति घृतप्रतीकः बृहता दिवि स्पृशेति दिवि स्पृशा द्युमदिति द्युमत् वीति भाति भरतेभ्यः शुचिः त्वाम् अग्ने अङ्गिरसः गुहा आहितम् अन्विति अविन्दन् शिश्रियाणम् वने वन इति वने वने सह जायसे मध्यमानः सहः महत् त्वाम् आहुः सहसः पुत्रम् अङ्गिरः यज्ञस्य केतुम् प्रथमम् पुरोहितमिति पुरोहितम् अग्निम् नरः त्रिशधस्थ इति त्रिसधस्थे समिति इन्धते इन्द्रेण देवैः सरथमिति सारथम् सः बर्हिषि सीदत् नीति होता यजता या सुक्रतुः त्वाम् चित्
चित्रश्लवस्तमेति चित्रश्लवः तमाहवन्ते विक्षुजन्तवः शोचिष्केशमिति शोचिः केशं पुरुप्रियेति पुरुप्रिया अग्ने हव्याय वोढवे सखायः समिति वः सम्यञ्चम् इषम् स्तोमं च अग्नये परिशिष्ठाय क्षितीनाम् ऊर्जः नप्त्रे सहस्वते सगं समिति सं इत युवसे वृषन् अग्ने विश्वानि अर्यः इडः पदे समिति इध्यसे सह नः वसूनि एति भरा एना वः अग्निं नमसा ऊर्जः नपातम् एति हुवे प्रियं चेतिष्ठम् अरतिं स्वध्वरमिति सु अध्वरं विश्वस्य दूतम् अमृतं सह योजते अरुषः विश्वभोजसेति विश्वभोजसा सह दुद्रवत् स्वाहुत इति सु आहुतः सुब्रह्मेति सुब्रह्मा यज्ञः सुशमीति सुशमी वसूनां देवं राधः जनानाम् उदिति अस्या शोचिः अस्तात् आजुह्वानस्येत्य आजुह्वानस्य मीढुषः उदिति धूमासः अरुषासः दिवि स्पृश इति दिवि स्पृशः समिति अग्निम् इन्धते नरः इन्द्रेण देवैः सरथमिति सारथं सह बर्हिषि सीदत् नीति होता यजथाय सुक्रतुरिति सुक्रतुः त्वां चित्रश्लवस्तमेति चित्रश्लवः तमाहवन्ते विक्षुजन्तवः शोचिष्केशमिति शोचिः केशं पुरुप्रियेति पुरुप्रिया अग्ने हव्याय वोढवे सखायः समिति वः सम्यञ्चम् इषम् स्तोमं च अग्नये परिशिष्ठाय क्षितीनाम् ऊर्जः नप्त्रे सहस्वते सगं समिति सं इत युवसे वृषन् अग्ने विश्वानि अर्यः वसूनां देवं राधः जनानाम् उदिति अस्या शोचिः अस्तात् आजुह्वानस्येत्य आजुह्वानस्य मीढुषः उदिति धूमासः अरुषासः दिवि स्पृश इति दिवि स्पृशः समिति अग्निम् इन्धते नरः अग्ने वाजस्य गोमत इति गोमतः ईशानः सहसः यहो इति अस्मे इति धेहि जातवेद इति जातवेदः महीश्रवः सह इदानः वसुः कविः अग्निः ईडेन्यः गिरा रेवत् अस्मभ्यमित्यस्माभ्यम् पुर्वणीकेति पुरु अनीकादिदिः क्षपः राजन् उतात्मना अग्ने वस्तोः उत उषसः सह तिग्मजम्भेति तिग्मा जम्भा रक्षसः दः प्रति एति ते अग्ने इधीमहि द्युमन्तमिति द्युमन्तं देवा अजरं यत् हा स्यात् पणीयसि समिदिति सम इत दीदयति द्यवि इषम् स्तोतृभ्य इति स्तोतृभ्यः एति भरा एति ते अग्ने ऋचा हविः शुक्रस्य ज्योतिषः पते सुश्चन्द्रेति सुचन्द्रादस्मा विष्पते हव्यवाडिति हव्यवाट् तुभ्यं हूयते इषम् स्तोतृभ्य इति स्तोतृभ्यः एति भरा उभे इति सुश्चन्द्रेति सुचन्द्रात् सर्पिषः दर्पी इति श्रीनीशे आसनी उतो इति नः उदिति पुपूर्याः उक्थेषु शवसः पते इषम् स्तोतृभ्य इति स्तोतृभ्यः एति भरा अग्ने एतम् अद्य अश्वं न स्तोमैः कर्तुं न भद्रं हृदि स्पृशमिति हृदि स्पृशं हृद्यामातय ओहैः अध हि अग्ने कर्तोः भद्रस्य दक्षस्य साधोः रथिः ऋतस्य बृहतः बभूथ आभिः ते अद्य गीर्भिः गृह्णन्तः अग्ने दाशे मा प्रेति ते दिवः न स्तनयन्ति शुष्मा आह एभिः नः अर्कैः भव नः अर्वाङ् सुवः न ज्योतिः अग्ने
विश्वेभिः सुमना इति सोमना आह अनीकैः अग्निं होतारं मन्ये एदास्वन्तं वसो ओहो सूनुं सहसः जातवेदसमिति जाता वेदसं विप्रं न जातवेदसमिति जाता वेदसं यः ऊर्ध्वयात् स्वध्वर इति सो अध्वरः देवः देवाच्या कृपा घृतस्य विभ्राष्टिमिति विभ्राष्टिम् अन्विते शुक्रशोचिष इति शुक्रशोचिषः आजुह्वानस्येत्य आजुह्वानस्य सर्पिषः अग्ने त्वं नः अन्तमः उत त्राता शिवः भव वरूथ्यः तं त्वा आशोचिष्ठादिदिवः सुम्नाय नूनम् ईमहे सखिभ्य इति सखीभ्यः वसुः अग्निः वसुश्रवा इति वसुश्रवाः अच्छा नक्षीद्युमत्तम इति द्युमत्तमः रयिं दः इन्द्राग्निभ्यामिति इन्द्राग्निभ्यां त्वा आसयुजेति सा युजा आयुजा युनज्मे आघाराभ्यामित्या आघाराभ्यां तेजसा वर्चसा उक्थेभिः स्तोमेभिः छन्दोभिरिति छन्दःभिः रय्यै पोषाय सजातानामिति सा जातानां मध्यमस्थेयायेति मध्यमस्थेयाय मया त्वा आसयुजेति सा युजा आयुजा युनज्मि अम्बा दुला नितत्निरिति नितत्निः अभ्रयन्ति मेघयन्ति वर्षयन्ति चुपुणीका नाम असि प्रजापतिनेति प्रजापतिना त्वा विश्वाभिः धीभिः उपेति दधामि पृथिवी उदपुरमित्युदापुरम् अन्नेन विष्टा मनुष्याः ते गोप्तारः अग्निः वियत्त इति वियत्तः अस्यां ताम् अहं प्रेतिपद्ये सा मे शर्मा च वर्मा च अस्तु अधिद्यौरित्यधिद्यौः अन्तरिक्षं ब्रह्मणा विष्टा मरुतः ते गोप्तारः वायुः वियत्त इति वियत्तः अस्यां ताम् अहं प्रेतिपद्ये सा मे शर्मा च वर्मा च अस्तु द्यौः अपराजितेत्यपराजिता अमृतेन विष्टा आदित्याः ते गोप्तारः सूर्यः वियत्त इति वियत्तः अस्यां ताम् अहं प्रेतिपद्ये सा मे शर्मा च वर्मा च अस्तु बृहस्पतिः त्वा आसादयतो पृथिव्याः पृष्ठे ज्योतिष्पतिं विश्वस्मै प्राणायेति प्राणाय अपानायेत्यपानाय विश्वं ज्योतिः यच्छ अग्निः ते अधिपतिरित्यधिपतिः विश्वकर्मेति विश्वकर्मा त्वा आसादयतो अन्तरिक्षस्य पृष्ठे ज्योतिष्पतिं विश्वस्मै प्राणायेति प्राणाय अपानायेत्यपानाय विश्वं ज्योतिः यच्छ वायुः ते अधिपतिरित्यधिपतिः प्रजापतिरिति प्रजापतिः त्वा आसादयतो दिवः पृष्ठे ज्योतिष्पतिं विश्वस्मै प्राणायेति प्राणाय अपानायेत्यपानाय विश्वं ज्योतिः यच्छ परमेष्ठी ते अधिपतिरित्यधिपतिः पुरोवातसनिरिति पुरोवातसनिः असि अभ्रसनिरित्यभ्रसनिः असि विद्युत्सनिरिति विद्युत्सनिः असि स्तनयित्नुसनिरिति स्तनयित्नुसनिः असि वृष्टिसनिरिति वृष्टिसनिः असि अग्नेः यानि असि देवानाम् अग्नेयानीत्यग्ने यानि असि वायोः यानि असि देवानाम् वायो यानीति वायो यानि असि अन्तरिक्षस्य यानि असि देवानाम् अन्तरिक्षयानीत्यन्तरिक्षा यानि असि अन्तरिक्षम् असि अन्तरिक्षाय त्वा सलिलाय त्वा आसर्णिकाय त्वा सतीकायेति सातीकाय त्वा आकेताय त्वा प्रचेतस इति प्रचेतसे त्वा विवस्वते त्वा दिवः त्वा ज्योतिषे आदित्येभ्यः त्वा ऋचे त्वा
रुचे त्वा भासे त्वा ज्योतिषे त्वा यशोदामिति यशः दां त्वा यशसि तेजोदामिति तेजः दां त्वा तेजसि पयोदामिति पयः दां त्वा पयसि वर्चोदामिति वर्चः दां त्वा वर्चसि द्रविणोदामिति द्रविणः दां त्वा द्रविणे साधयामि तेन ऋषिना तेन ब्रह्मणा तया देवतया अंगिरस्वत् ध्रुवा सीदा भूयस्कृदिति भूयः कृत असि वरिवस्कृदिति वरिवः कृत असि प्राची असि ऊर्ध्वा असि अंतरिक्षसदित्यन्तरिक्षासत् असि अंतरिक्षे सीदा अप्सुषदित्यप्सुसत् असि श्येनसदिति श्येनसत् असि गृध्रसदिति गृध्रासत् असि सुपर्णसदिति सुपर्णसत् असि नाकसदिति नाकसत् असि पृथिव्याः त्वा द्रविणे साधयामि अंतरिक्षस्य त्वा द्रविणे साधयामि दिवः त्वा द्रविणे साधयामि दिशां त्वा द्रविणे साधयामि द्रविणोदामिति द्रविणः दां त्वा द्रविणे साधयामि प्राणमिति प्राणं मे पाहि अपानमित्यपानं मे पाहि व्यानमिति विअनं मे पाहि आयुः मे पाहि विश्वायुरिति विश्वा आयुः मे पाहि सर्वायुरिति सर्वा आयुः मे पाहि अग्ने यत् ते परं हृत नामातौ एति इहि समितिरभावहै पाञ्चजन्येष्विति पाञ्चजन्येषु अपीति एधि अग्ने यावा आह अयावाः एवा आह उमा आह शब्दः सगरः सुमेक इति सुमेकः अग्निना विश्वाशात् सूर्येण स्वराडिति स्वराट् कृत्वा शचीपतिः। ఓం నమో దివ్యమాంగళ్యమూర్త్యై నమో నమః. అదిగో చక్కని మాంగళ్యాభరణాలు, రత్నాలు పొదిగినటువంటి కేయూరాలు, భుజకీర్తులు మొదలైనటువంటి విశేష ఆభరణ మాంగళ్యాభరణాలను ధరించి మాతృమూర్తి స్వర్ణ సింహాసనం మీద చక్కగా కొలువున్నటువంటిదై సమస్తమైనటువంటి పరిమళభరితమైనటువంటి శ్రీగంధాది విశేషాలను చక్కగా ధరించి ఆశీర్వదించి అనుగ్రహిస్తున్నారు. పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి కైంకర్యపరులు అదిగో చక్కగా మాంగళ్య రూపంలో అమ్మవారిని అనేక విధాలుగా చక్కగా ఉపచారాలు, సేవలను, రాజోపచార భక్తోపచారాది సేవలను అందించారు. చక్కని సాంబ్రాణి పరిమళయుతమైనటువంటి విశేషాలతో అమ్మవారిని ఉపాసనాగ్ని రూపమైనటువంటి యజ్ఞకర్మతో స్వామివారిని అమ్మవారిని చక్కగా అర్చించారు. అద్భుతమైనటువంటి పరిమళభరితమైన శ్రీగంధ విశేషాలను అమ్మవారి యొక్క స్వరూపమ సాంకేతిక రూపమైనటువంటి మాంగళ్య ఆభరణాలకు చక్కగా అలంకరిస్తూ అత్యంత పరిమళభరితమైనటువంటి పుష్పహార విశేషాలతో అమ్మవారి యొక్క ఆ సాంకేతిక రూపమైనటువంటి మాంగళ్య స్వరూపంలో అదిగో చక్కగా అర్చించి ఆరాధించారు. మాంగళ్యాభరణై చిత్రై ముక్తాహారై విభూషితే తాటంకై అవతంసైశ్చ శోభమానముఖంబుజే. అమ్మా, అనేక విధాలైనటువంటి మాంగళ్య ఆభరణాలతో, చిత్ర విచిత్రమైన కాంతులీనేటువంటి ముక్తాహారాలతో, విభూషితమైనటువంటి విభూషితురాలైనటువంటి దివ్య రూపంతో ఉన్న అమ్మవారి అదిగో మాంగళ్య ధారణను స్వీకరిస్తారు స్వామివారి ద్వారా. గోవింద. ఆధూయమాన ఇత్యాధూయమానః వాయుః పూయమానః మిత్రః క్షీరశ్రీరితి క్షీరాశ్రీః మంథీ సక్తుశ్రీరితి సక్తుశ్రీః వైశ్వదేవ ఇతి వైశ్వదేవః ఉన్నీత ఇత్యుత్ నీతః రుద్రః ఆహుత ఇత్యాహుతః వాయుః ఆవృత్త ఇత్యావృత్తః నృచక్ష ఇతి నృచక్షాః ప్రతిఖ్యాత ఇతి ప్రతిఖ్యాతః భక్షః
आगत इत्यागतः पितॄणां नाराशगं सः असुः आत्तः सिन्धुः अवभृथमित्यवभृथम् अवप्रयन्नित्यवप्रयन् समुद्रः अवगत इत्यवगतः सलिलः प्रप्लुत इति प्रप्लुतः सुवः उदृचमित्युतूर्चं यतः कृत्तिकाः नक्षत्रम् अग्निः देवता अग्नेः रुचः स्था प्रजापतेरिति प्रजापतेः धातुः सोमस्य रुचे त्वा आरुचे त्वा आद्युते त्वा भासे त्वा आज्योतिषे त्वा संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्पागस्तेजस्वानातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
रोहिणी नक्षत्रं प्रजापतिरिति प्रजापतिः देवता मृगशीर्षमिति मृगशीर्षं नक्षत्रं सोमः देवता आर्द्रा नक्षत्रं रुद्रः देवता पुनर्वसु इति पुनः वसु नक्षत्रम् अदितिः देवता दिश्यः नक्षत्रं बृहस्पतिः देवता आश्लेषा इत्याश्लेषाः नक्षत्रं सर्पाः देवता मघाः नक्षत्रं पितरः देवता फल्गुनी इति नक्षत्रम् अर्यमा देवता फल्गुनी इति नक्षत्रं भगः देवता हस्तः नक्षत्रं सविता देवता चित्रा नक्षत्रम् इन्द्रः देवता स्वाति नक्षत्रं वायुः देवता विशाखे इति विशाखे नक्षत्रम् इन्द्राग्नि इति इन्द्र अग्नि देवता अनुराधा इत्यनुराधाः नक्षत्रं मित्रः देवता रोहिणी नक्षत्रम् इन्द्रः देवता विचृताविति विचृतौ नक्षत्रं पितरः देवता अषाढाः नक्षत्रम् आपः देवता अषाढाः नक्षत्रं विश्वे देवाः देवता श्रोणा नक्षत्रं विष्णुः देवता श्रविष्ठाः नक्षत्रं वसवः देवता शतभिषगिति शताभिषक् नक्षत्रम् इन्द्रः देवता प्रोष्ठपदा इति प्रोष्ठपदाः नक्षत्रम् अजः एकपादित्येकापात् देवता प्रोष्ठपदा इति प्रोष्ठपदाः नक्षत्रम् अहिः बुद्धियः देवता रेवती नक्षत्रं पूषा देवता अश्वयुजावित्यश्वायुजौ नक्षत्रम् अश्विनौ देवता अपभरणीरित्यपभरणीः नक्षत्रं यमः देवता यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा पूर्णा पश्चात् यत् ते देवाः अदधुः